श्रीरामकृष्ण मंगलशासनम्। मंगलं देशिकेन्द्राय यमिनं चक्रवर्तिने पराशक्ति स्वरूपिणे देवी मात्र च मंगलम्। सत्यसन्धस्य भक्तस्य क्षुधिरामस्य सूनवे गदाधराय मेदिन्याम् अवतीर्णाय मंगलम्। गदाधरासुनाम्ने च भक्त्या वेष्टितचेतसे अनादृतान्यवेद्याय मंगलं ब्रह्मचारिणे भवतारणदक्षाय सन्निधौ दक्षिणेश्वरे अपूर्वकालिका पूजा निरतायास्तु मंगलम्। मथुरानाथ विश्वास सेवानिर्वृतचेतसे तपश्चरणशीलाय यज्ञसायास्तु मंगलम्। साधकव्याजसन्निष्ठ सर्वाम्नाय सुवर्त्मने सर्वतन्त्रस्वतन्त्राय नित्यसिद्धाय मंगलम्। तपसि ब्रह्मचर्ये च यासस्य सहधर्मिणी तस्य श्रीशारदा देव्या भर्ते भवतु मंगलम्। तोतापुरीयते प्राप्त चरमाश्रमहेतुके समाधानिर्विकल्पाख्ये सुदीर्घस्थाय मंगलम्। स्थिताय मातुरादेशात् जगतोद्धारकारणात् पूर्णान्तस्थितो भाव मुखे भवतु मंगलम्। पश्यते मातरं श्रीषु निष्पिण्डं काञ्चनं तथा सर्वभूतेषु च ब्रह्मा मायातीताय मंगलम्। सदारपि विरक्तानं यतीनां पुरतस्तुय सदाशिवस्वरूपाय तस्मै भवतु मंगलम्। ब्रह्मानन्दादिशिष्य गणपूज्यपदायते तेषु दीप्तात्मबोधाय परमहंसाय मंगलम्। गर्जद्वेदान्तसिंहेन विवेकानन्दरूपिणम् अपास्तनिद्रभूरेण तारितस्मै च मंगलम्। संसारसागरतारं सेतुभूताङ्घ्रिरेणवे गुरवे सर्वलोकानां रामकृष्णाय मंगलम्। ॐ स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय मंगलम्। मंगलं गुरुदेवाय देव्यै मात्रे च मंगलम्। मंगलं भक्तवृन्देभ्यः सर्वलोकाय मंगलम्। मंगलं भक्तवृन्देभ्यः सर्वलोकाय मंगलम्। मंगलं भक्तवृन्देभ्यः